सुप्रभातं छात्राः। संप्रति सैनिक विद्यालये भवताम् अन्तर्जालमुखेन स्वागतं वच्मि। इदानीं वयं नवमकक्षायाः प्रथमं पाठं भारती वसन्तगीतिः इति पाठं पठामः। सर्वेभ्यः स्वागतं। प्रथमपाठस्य नाम वर्तते भारती वसन्तगीतिः इति। एषा कविता वर्तते संस्कृतस्य आधुनिक कविषु अन्यतमः जानकीवल्लभशास्त्री महोदयः तेन रचितात् काव्यात् काकली नामकात् काव्यात् संगृहीतं वर्तते इयं कविता। यथा भारती वसन्तगीतिः, अस्यां कवितायां कविः भारतीम् अर्थात् सरस्वतीं प्रकृत्याः सौन्दर्यं दृष्ट्वा वीणां निनादयितुं प्रार्थयते। इयञ्च कविता अतीव मनोहारिणी वर्तते। अत्र वयं शब्दालङ्कारान् पश्यामः। सुमधुरता संस्कृतभाषायाः मधुरभाषायाः सुमधुराणि पदानि प्रयुक्तानि वर्तन्ते अस्यां कवितायां। प्रकृतेः विविधानि मुखानि अतीव रञ्जकतया वर्णितानि वर्तन्ते अस्यां कवितायां। नवमकक्षायां भवन्तः भाषायाः उपरि किञ्चित् प्रभुत्वं साधितवन्तः इति नूतनानां शब्दानां प्रयोगः अपि बहु आकर्षकः भवेत्। एवं शब्दानां वाङ्मयं शब्दशक्तिः भवतां वर्धते, भवतां मेधाशक्तिः कल्पनाशक्तिः च वर्धेत इत्यस्मात् कारणात् एषा कविता वर्तते। अत्र कवेः कल्पना अतिमधुरा वर्तते। एषा हृदयस्पर्शी कल्पना भवतां मनस्सु स्थिरतां प्राप्नोति इति अभिलषन् इदानीं कवितायाः आरम्भं करोमि। प्रथमं तावत् कवितायाः आदर्शवचनं करोमि, तदनन्तरं भवताम् अनुवाचनम् अपि सहैव अहमेव करिष्यामि, यतः वयम् इदानीं जालपुटे स्मः। यथा इदानीं कवितायाः आरम्भं कुर्मः। सैनिकविद्यालयस्य संस्कृतकक्षा वर्तते इयं। नवमकक्षायाः प्रथमपाठः कवितारूपेण वर्तते भारती वसन्तगीतिः इति। अस्याः रचयिता जानकीवल्लभशास्त्री महोदयः तेन रचितात् काव्यात् काकली नामकात् काव्यात् इयं कविता संगृहीता वर्तते। मै डियर् स्टुडेण्ट्स्, टुडे वि आर् हियर् इन् द संस्कृत क्लास् आफ् क्लास् 9 CBSE textbook. In the first lesson, we have got the name of the poem is Bharati Vasantagitihi. It is written by the modern poet in the Sanskrit, that is Janaki Vallabha Shastri, and from his book, that is Kakali, from the novel Kakali, this poem is collected. Today, in this poem, the poet wishes that by looking at the beauty of the nature, let the goddess Saraswati tune her Veena. That means, let us her play her Veena. Let us first, as a model reading, I will read the poem, then I will follow it with the meaning. Idanim kavitam patham. Bhavatam purastat kavita vartate iyam tavat kavita Bharati Vasanta Gheetihi iti vartate. निनादय नवीनामये वाणि वीणां, निनादय नवीनामये वाणि वीणां, मृदुं गाय गीतिं, मृदुं गाय गीतिं ललित नीतिलीनां, मृदुं गाय गीतिं ललित नीतिलीनां, मधुरमञ्जरी पिञ्जरी भूतमालाः, मधुरमञ्जरी पिञ्जरी भूतमालाः, वसन्ते लसन्तीह सरसा रसाला, वसन्ते लसन्तीह सरसा रसाला, कलापाः ललित कोकिल काकलीनां, कलापाः ललित कोकिल काकलीनां, निनादय नवीनामये वाणि वीणां, निनादय नवीनामये वाणि वीणां, मृदुं गाय गीतिं ललित नीतिनीनां,
मधुर मंजरी पिंजरी भूतमालाः वसन्ते लसन्तीह सरसारसालाः कलापाः ललित कोकिल काकलीनां निनादय नवीनामये वाणीवीणां। हे वाणी, वाणी नाम सरस्वती, हे वाणी वीणां निनादय, भवती वीणां वादयतु कीदृशां नवीनामये, नवीनामये वीणां निनादय। हे वाणी नवीनामये वाणी निनादय मृदुं गाय गीतिं, गीतिं गायतु, तत् सा गीतिः कीदृशी स्यात्, मृदु स्यात्। मृदुं गाय गीतिं ललित नीतिलीनां, ललित नीतिलीनां गीतिं मृदुं गाय। एवं मधुर मंजरी पिंजरी भूतमालाः, मधुर सुमधुराणि आकर्षकाणि, मंजर्यः नाम सहकारवृक्षस्य पुष्पाणि, पिंजरी भूतमालाः पीतवर्णाकृतानि पुष्पाणि मालाः एव वर्तन्ते। वसन्ते वसन्तकाले, इदानीं वसन्तसमये, लसन्ति शोभन्ते इह अत्र भूलोके परिसरे प्रकृतौ सरसाः रसालाः, रसालानां वर्णः पिंजरी भूतमालाः, अर्थात् रसानां वर्णः पीतवर्णः वर्तते, ताः रसालाः सरसाः वर्तन्ते, ते वसन्ते लसन्ति इति कवेः आशयः। अर्थात् हे वाणी नवीनामये वीणां निनादय, अन्वयं पश्यामः, हे वाणी हे सरस्वती नवीनामये नूतनं वीणां निनादय, वीणारवं वादय, तत् कीदृशं भवेत्, गीतिं गाय, कीदृशं गीतिं, ललित नीतिलीनां गीतिं मृदुं गाय। वीणायाः रवेण सह गीतिः भवेत्, सा गीतिः ललित नीतिलीना भवेत्, तदैव तथैव मृदु च भवेत्, तादृशीं गीतिं त्वं गाय इति सरस्वतीं प्रार्थयति। इदानीं कालः कीदृशः अस्ति नाम तत् वर्णयति, मधुर मंजरी पिंजरी भूतमाला, मंजरी पुष्पाणां माला, अर्थात् मधुर मंजरी अर्थात् आकर्षकाणि पुष्पाणि, पिंजरी पिंजरी नाम पीतवर्णानि, भूतमाला माला इव सन्ति पिंजर्यः पीतवर्णामृतानि पुष्पाणि। वसन्ते, इदानीं कालः कीदृशः, वसन्तकालः अस्ति, सरसाः रसालाः अपि लसन्ते आम्रवृक्षेषु, रसालः नाम आम्रफलम्, आम्रफलानि पीतवर्णानि सरसानि भवन्ति, सर्वेषाम् आकर्षकाणि, तथा फलानां राजा भवति रसालः, तादृशः रसालः सरसाः वसन्तकाले लसन्ति। इत्यस्मात् तादृशे काले हे सरस्वती भवती वीणां वादयतु इति कविः प्रार्थनां करोति। भवताम् आकर्षणाय किञ्चित् आङ्ग्लभाषायां वदामि। हे वाणी, द पोएट टेल्स, ही इज रिक्वेस्टिंग गॉडेस सरस्वती, वीणां निनादय, प्लीज प्ले द वीणा, हौ नवीनामये, प्लीज प्ले द न्यू ट्यून्स इन युवर वीणा, मृदुं गाय गीतिं, सिंग द मेलोडियस सॉन्ग, एंड दैट सॉन्ग ललित नीति लीनाम, इट शुड बी हैविंग हाई मॉरल्स, सच ए हाई मॉरल्स यू हैव टू सिंग द सॉन्ग एंड विथ योर द ट्यून ऑफ वीणा, बिकॉज नाउ मधुर मंजरी द फ्लवर्स आर लाइक गार्लैंड्स, पिंजरी भूतमालाः येलोइश फ्लवर्स, दे आर लुकिंग लाइक गार्लैंड्स, वसन्ते दिस इज द स्प्रिंग सीजन, वसंतकालः, लसन्ति सरसाः रसालाः, रसालाः इज वेरी इंपॉर्टेंट, रसाला मीन्स मैंगोस, मैंगोस इन द येलो कलर, दे आर शाइनिंग इन द ट्रीज, द फ्लवर्स आर शाइनिंग इन सच अ प्लेजेंट सिचुएशन, माय डियर सरस्वती यू आल्सो गेट एक्साइटेड एंड ट्यून द न्यू ट्यून, सो द एंटायर नेचर इज एंजॉयिंग द ब्यूटी, यू आल्सो गेट हैप्पी
and make the new tunes. That is the meaning of the first stanza. So here we should observe the beauty of the verse that Janaki Vallabhbhai Shastri ji has used. That is the beauty of the Sanskrit. Shall we go to the second stanza? Here, idani again once again I will do the model reading. Adarshavachanam karami. Vahati mandamandam sanire samire. Vahati mandamandam sanire samire. Kalindatmajayah savanirathire. Kalindatmajayah savanirathire. Natam panktimalokya madhumadhavinam. Natam panktimalokya madhumadhavinam. Ninadaya navinamaye vani. Vahati mandamandam sanire samire kalindatmajaya savanirathire natam panktimalokya madhumadhavinam ninadaya navinamaye vani veenam. Here the meaning. Vahati mandamandam sanire samire. Vahati chalati. Mandamandam mandam mandam sanire samire shanai shanai chalati. Mandamandam nama shanai shanai sanire nirena sahitam saniram artat nadya tire samiraha samiraha nama vayu pavanaha pavanaha mandamandam nadya tire vahati chalati. कलिंदात्मजायाः कलिंदात्मजा नाम यमुना यमुनायाः नाम कालिंदी नाम यमुना नदी. कलिंदात्मजायाः कलिंदा आत्मजा नाम पुत्री कलिंदस्य पुत्री कलिंदात्मजा. कलिंदात्मजायाः सवा नीरतीरे अर्थात यमुनायाः तीरे शीतलं पावनं यमुनायाः तटं. तादृशे तटे मंदमंदम सनीरे समीरः वहति यमुनायाः तीरे पवनः समीरः वायुः मंदमंदम शनैः शनैः वहति. नतां पंक्तिम आलोक्य नतां नम्राम विनम्रम पंक्तिम गणम आलोक्य दृष्ट्वा मधु माधवीनां. मधु इति एका वल्लरी माधवी इति अपरा वल्लरी. एते वल्लव्यौ परस्परं सर्वदा मिलित्वैव तिष्ठतः अन्योन्याश्रयत्वं मधुमाधवीनाम्. अतः अतीव सुन्दर मेलनं भवति मधुमाधवीनाम्. अर्थात् कलिन्दात्मजायाः तीरे मधुमाधवीनां नतां पंक्तिम् आलोक्य निनादय नवीनामये वाणीवीनाम्. हे सरस्वती भवती किं करोतु यमुनायाः तीरे नद्याः तीरे समीरः शनैः शनैः चलति. एवं कलिन्दात्मजायाः सवानीरतीरे अर्थात् यमुनायाः तीरे मधुमाधवीनां नतां पंक्तिम् अवलोक्य. मधुमाधवी इति लते नताः स्तः ते नद्याः तीरे पवनेन सह नताः स्तः ताम् आलोक्य वीणां वाणी निनादया. हियर द पोएट इज डिस्क्राइबिंग द ब्यूटी ऑफ द बैंक ऑफ द रिवर यमुना. द नेम ऑफ यमुना इज यूज्ड हियर एज ए कलिंदात्मजान. व्हाट डज ही टेल्स लेट अस सी. वहति ब्लोइंग मंदमंदम स्लोली समीरे ऑन द वाटर्स समीरे. द विंड इज ब्लोइंग very slowly on the top of the river water. Kalindatmajayah. Kalindatmaja means Yamuna river. Sava neeratire on the banks of the Yamuna river. Natam bent. Panktim the sequence of avalokya drishtva. See after see. Madhu Madhavi nam. Madhu Madhavi is the names of the creepers. These creepers always stay together and they are dancing with the wind which is blowing on the
bank of the river Yamuna. Looking at the beauty of these Madhu and Madhavi, and looking at the calmness, quietness and the happiness in which the wind is blowing on the bank of river Yamuna, my dear Saraswati, hey Vani, my dear Saraswati, Vinavina Maye Vinam Ninadaya, please play the new tunes which will make the people happy. Because in this situation, that means in the Vasanta, in the Vasanta Rutu, everything in the nature is looking beautiful. That's why Saraswati, you also feel the beauty and you also play new tunes with your Veena. It is the request from the poet. Such a beautiful poem describing the beauty of the nature. Now I will give you some time. Please note down the poem and practice it. Thank you.